श्रीगङ्गास्तोत्रम् देवि सुरेश्वरि भगवति गङ्गे त्रिभुवनतारिणि तरलतरङ्गे शङ्करमौलिविहारिणि विमले मम मतिरास्तां तव पदकमले भागीरथिसुखदायिनि मातास्तव जलमहिम ख्याता नाहं जाने तव महिमानं पाहि कृपाम इमज्ञानम् हरिपदपाद्यतरङ्गिणि गङ्गेहिमविधुमुक्ताधवलतरङ्गे दूरीकुरु मम दुष्कृतिभारम् कुरु कृपया भवसागरपारम् तव जलममलम् यो न निपीतम् परमपदम् खलु तेन गृहीतम् मातर्गङ्गे त्वयि यो भक्तः किल तं द्रष्टुं न मयः शक्ता पतितोद्धारिणि भंगे, खण्डतगिरिवरमण्डितभङ्गे भीष्मजननि हे मुनिवरकन्ये पतितनिवारिणि त्रिभुवनधन्ये कल्पलतामिव फलदाम् लोके प्रणमति यस्त्वाम् न पतति शोके पारावारविहारिणि गङ्गे विमुखयुवतिकृतरङ्गे तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः जाह्नवि गङ्गे कलुषविनाशिनि महिमोत्तुङ्गे पुनरसदङ्गे पुण्यतरङ्गे जय जय जाह्नविकरुणापाङ्गे इन्द्रमुकुटमणिराजितचरणे सुखदे शुभदे भृत्यः शरण्ये रोगं शोकं, तापं, पापं हरमे भगवति कुमवति कलापं, त्रिभुवनसारे वसुधाहारे त्वमसि गतिर्मम खलु संसारे अलकानन्दे परमानन्दे कुरु करुणामयिकातरवन्दे तव तटनीकटे यस्य निवासः खलु वैकुण्ठे तस्य निवासः वरमिह नीरे कमठो मीनः किं वा तीरे शरटः क्षीणः अथवा श्वपचो मलिनो दीनस्थव न हि दूरे नृपतिकुलीनः भो भुवनेश्वरि पुण्ये धन्ये देवि द्रवमयि मुनिवरकन्ये गङ्गास्थवमिमममलं नित्यम् पठति नरो यः स जयति सत्यम् येषां हृदये गङ्गा भवति सदा सुखमुक्ति मधुराकान्ता पञ्चिकाभिः भिः गङ्गास्तोत्रमिदम् भव सारम् विमलं सारम् शङ्करसेवकशङ्कररचितम् पठति सुखीस्तव इति च समाप्तः इति श्रीमच्छङ्कराचार्यकृतं श्रीगङ्गास्तोत्रम्